अग्निर्जामग्निदेवता अग्निजमसुरापातो नरुता नरुता प्रभो पश्चिमे वरुणो पातो वायव्ये वायुदेवता उत्तरे धनदा पातो ऐश्वरमेश्वर प्रभो ऊर्ध्वे पितामहो पातो धूनन्दं विभूषणा एवं दशो दिशो रक्ष्ये गृह्णन्तु कुसुमाञ्जलि इंद्रादिदशदिगपालिभ्यो चरणारविन्दजुगले पुष्पाञ्जलि समर्पयामि नमस्कारं करोमि पूर्वसवर्गानन्दनागाय नमः अर्धं पुष्पाणि भूषण नागाय नमः पुष्पं समर्पयामि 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 गङ्गादष्टकुलनागेभ्यो पञ्चामृतेन स्नापयामि सिद्धोदकेन मार्जयामि पुष्पाणि भूषण स्वाहा दीपं स्वाहा दक्षिणमदैव दारुणमजावगुण्डनाय मुद्रां प्रदेकरण महामुद्राय परिमिकरणानि नमः ज्ञानाय नमः वैराग्याय नमः ऐश्वर्याय नमः ब्राह्मणाय नमः महालक्ष्मी हस्तमुद्रादलकं गृहीत्वा सर्वेभ्यो दीर्घेजा पृथिवीमनुजनन्तरिक्षदेवेभ्यो अनन्ताय अष्टकुलनागेभ्यो इदं इदं प्रदलविदं साम्प्रतप्रस्तरणमसि।